श्री श्रीमहाचण्डी अष्टोत्तरशतनामावली ॐ महेश्वर्यै नमः ॐ महादेव्यै नमः ॐ जयन्त्यै नमः ॐ सर्वमङ्गलायै नमः ॐ लज्जायै नमः ॐ भगवत्यै नमः ॐ वन्द्याय नमः ॐ भवान्यै नमः ॐ पापनासिन्यै नमः ॐ चण्डिकायै नमः ॐ कालरात्र्यै नमः ॐ भद्रकाल्यै नमः ॐ अपराजितायै नमः ॐ महाविद्यायै नमः ॐ महामेधायै नमः ॐ महामायायै नमः ॐ महाबलायै नमः ॐ कात्यायन्यै नमः ॐ जयायै नमः ॐ दुर्गायै नमः ॐ मन्दारवनवासिन्यै नमः ॐ आर्यायै नमः ॐ गिरिसुताय नमः ॐ धात्र्यै नमः ॐ महिषासुरघातिन्यै नमः ॐ सिद्धियै नमः ॐ बुद्धिदायै नमः ॐ नित्यायै नमः ॐ वरदायै नमः ॐ र्णिन्यै नमः ॐ अम्बिकायै नमः ॐ सुखदायै नमः ॐ सौम्यायै नमः ॐ जगन्मात्रे नमः ॐ शिवप्रियायै नमः ॐ भक्तसन्तापसंहार्यै नमः ॐ सर्वकामप्रपूरिण्यै नमः ॐ जगत्कर्त्यै नमः ॐ जगद्धात्र्यै नमः ॐ जगत्पालनतत्पराय नमः ॐ अव्यक्तायै नमः ॐ व्यक्तरूपायै नमः ॐ भीमायै नमः ॐ त्रिपुरसुन्दर्यै नमः ॐ अपर्णायै नमः ॐ ललितायै नमः ॐ विद्यायै नमः ॐ पूर्णचन्द्रनिभाननायै नमः ॐ चामुण्डायै नमः ॐ चतुरायै नमः ॐ चन्द्रायै नमः ॐ गुणत्रयविभागिन्यै नमः ॐ हेरम्बजनन्यै नमः ॐ काल्यै नमः ॐ त्रिगुणायै नमः ॐ यशोधराय नमः ॐ भूमायै नमः कलशहस्तायै नमः ॐ दैत्यदर्पनिघादिव्यै नमः ॐ बुद्ध्यै नमः ॐ कान्त्यै नमः ॐ क्षमायै नमः ॐ शान्त्यै नमः ॐ पुष्ट्यै नमः ॐ तुष्ट्यै नमः ॐ धृत्यै नमः ॐ मत्यै नमः ॐ वरायुधधगायै नमः ॐ धीरायै नमः ॐ गौर्यै नमः ॐ शाकम्भर्यै नमः ॐ शिवायै नमः ॐ अष्टसिद्धिप्रदायै नमः ॐ वामायै नमः ॐ नमः ॐ धर्मदायै नमः ॐ धनदायै नमः ॐ कामदायै नमः ॐ मोक्षदायै नमः ॐ अपराय नमः ॐ चित्स्वरूपायै नमः ॐ चिदानन्दायै नमः ॐ जयश्रियै नमः ॐ जयदायिन्यै नमः ॐ सर्वमङ्गलमाङ्गल्याय नमः ॐ जगत्रयहितैषिण्यै नमः ॐ सर्वाण्यै नमः ॐ पर्वात्यै नमः ॐ धन्यायै नमः ॐ स्कन्दमात्रे नमः ॐ अखिलेश्वर्यै नमः ॐ प्रसन्नार्तिहरायै नमः ॐ देव्यै नमः ॐ सुभगायै नमः ॐ कामरूपिण्यै नमः ॐ निराकारायै नमः ॐ साकारायै नमः ॐ महाकाल्यै नमः ॐ सुरेश्वर्यै नमः ॐ शर्वाय नमः ॐ श्रद्धायै नमः ॐ ध्रुवायै नमः ॐ कृत्याय नमः ॐ मृढान्यै नमः ॐ भक्तवत्सलायै नमः ॐ सर्वशक्तिसमायुक्तायै नमः ॐ शरण्यायै नमः ॐ सत्यकामदायै नमः इति श्रीचण्डी सम्पूर्णम्